अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृताम् धर्मसंस्थापनाथाय सम्भवा

श्रीकृष्णौ वन्दे जगद्गुरुम् जय श्रीकृष्ण ॐ श्री परमात्मने नमः श्रीमद् भगवद्गीता अथ षोडशोऽध्यायः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञैश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनम् दया भूतेष्वलो लुप्तुं मार्दवं रीरचापलं ते जक्षमाधृतिशौचमद्रोहो नाति मानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्चक्रोधः पारुष्यमेव च अज्ञानञ्चाभिजातस्य पार्थसम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायसुरी मता

प्रवृत्तिञ्च निवृत्तिञ्च जना न विदुरासुराः न शौचान्नापि चाचारो न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत्कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः श्रेयाय जगतोहिताः काममाश्रित्य दुष्पूरन्तम्भमानमदान्विता मोहाद् गृहीत्वा सद्ग्रा Bhante suci Pratā, cinta ma parimeyan cakra layan tā muttā sriṭā, kamu paboga parama ita waditinis citta, asa pa sa कामः क्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्यमया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम्

यक्षे दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु चौ आत्मसम्भाविता स्तब्ध धनमा नमदानविताः यजन्ते नाम यज्जैस्ते दम्भे नावेदिपूर्वकं अहंकारं परन्दर्पङ्का मं क्रोधैञ्च संसृताः मामात्मपरदे প্রদুশ্বইশ ক্রূরা সংসারেষ্টু নিজস্রশুভা আসু নি

Tasmade tatrayan tiade, eh tairbi muktakontiya, kamu dua ray stri birenarah, ajaratya manastre tato yati ti paraanggatim, ya sastra bidhi jawarta teka makara न सुखं न परांग गती तस्मा शास्त्र प्रमाणं ते कार्यकार्यव्यवस्थित ज्ञावा शास्त्रविध कर्म कर्तुहा ओ तत्सद्रीमद्भगवद्गीता उपनिषद सुब्रह्म विद्याशास्त्रे श्रीकृष्णन संवाद दैवासुरस विभाग योगो नाम षोडस ओम श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ सप्तदशो अध्यायः अर्जुन उवाच ये शास्त्र विधि मुत्सृज्य यजन्ते श्रद्धयान्विताः तेषानिष्टा तु का कृष्णा सत्मा होज्स्तम श्री भगवाच त्रिवधाते श्रद्धा दिनना सा स्वभाजा सात्विकी राजसी च तामसी चेति ताम् शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयम् पुरुषो यो यच्छद्रस एव सः यजन्ते सात्विका देवान् यक्स रक्षांसि राजसाः भूतगणाश्चान्ये यजन्ते तामसा जनाः अशास्त्र तप्यन्ते ये तपो जनाः दंभा हंकार संयुक्ता कामराग ओ तद्ग्राममचेतसः मां चैवान्तः तान् विद्या सुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्यतपस्तथादानन्तेषाम् शृणु आयु सत्व्य सुख प्रीतिवर्धना स्निग्धा स्थिराद्या आहारा सात्क्रिया कम ललवणति तीक्षण विदान आहाराजस्येष्टा शोकामय प्रदाः यातयामङ्गतरसं पूर्तिपर्युषितं च यत् उच्चिष्टमपि चामेद्यं ओ जनन्तामसप्रियम् अफलाकाङ् विधिदृष्टो य इज्यते यस्तव्यमे वेति मनः समाधाय स सात्विकः अभिसंधायतु फलं दंभार्थमपि चैव इज्यते भरतश्रेष्ठ तं यज्ञो विद्धि राजसं मंत्रहीनम दक्षिण श्रद्धा विरह यजनतामसरीचक्षसे द ीजगुरुप्राज पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते अनुद्वेगकरौ वाक्यम् सत्यम् प्रियहितञ्च यत् स्वाध्यायाभ्यसनञ्चैव वाङ्मयन्तप उच्यते मनःप्रसादर्षौं यत् ौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत्तपो मा न समुच्यते श्रद्धया परया तप्तन्तपस्तत्त्रिविधन्नरैः अफलाकाङ्क्षिभिर्युक्तै सात्विकं परिचक्षते सत्कारमानपूजार्थन् तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवम् मूढग्राहिणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानम् दीयते देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थम् फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्यातं तत्तामसमुदा ता तस्सदिति निर्देशो ब्रह्मणस्त्रिविद ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादो मृत्युदारित्य तपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलै यज्ञतपक्रियाः क्रिया विविधा क्रिय मोक्ष कांक्षि सद्भावे साधु च चे तत्ज्य प्रशस्ते कर्मणि तथा सच्छब्द यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तन्तपस्तप्तं कृतञ्च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य इह ॐ तस्सति श्रीमद्भगवद्गीतासु उपनिषदु ब्रह्म योगशास्त्रे योग शास्त्रीष्जुन संवाद श्रद्धात्रय विभाग योगो नाम सप्तशोध्याय ओम श्री कृष्णार्पणमस्तु सच्चिदानन्दं वासुदेवौ व्रजप्रियं धर्मसंस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरु कृष्णौ वन्दे जगद्गुरु श्रीगुरुचरण सरोजर ज निजमनुमुकुरु सुधारी दायक फल विमलजसु जोदाय तनु जानिके सुमिरौ पवन कुमार बलबुधि मोहि हरहु कलेस विकार कपि सतिमुलोकौजागर रामदूत अतुलित बलधामा अजनि पुत्र पवन सुतनामा महावीर विक्रम बजरङ्गी कुमति निवार सुमति के संगी कञ्चन बरन विराज सुबेसा कानन कुण्डल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे कान्धे मूज जने ऊसाजे शङ्कर सुवन केसरी नन्दन तेज प्रताप महा विद्यावान विद्यावान् कुनीयति चातुरराम काजकरिवेको घु चरित्र सुनिवे कोरसिया राम लखन सीता सूक्ष्मरूप रूप धरि लङ्करावा रूप धरि असुर संहारे चंद्र के काज सवारे लायस जीवन लखन जियाए, श्री रघुबीर हर शिर लाए रघुपति की बहुत बाइ तु प्रिय भरतै समभाई तुम रोजस गावे अस कहि श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनी सा नारद सारद सहित अहिसा जम कुबेर दिक पाल जहाते कवि को विद कै सकै ते तुम उपकार सुग्री बहि कीना राम मिलाय राजपद दीना तुमरो मंत्र विभीषण माना है सब जग जाना जुग सहस्रो जन पर भानु ही मधुर फल जानू प्रभु मुख मुखमानी जल लांघि गए अचरज नही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते राम दुआरे तुम रखवारे वो तन आज्ञा बिनु पैसारे सब सुख ल तुम्हारी सरना तुम रक्षक काहू को डरना आपन तेज सम्हारो आपै दीनो लोक हाकते कापे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नासै रोग हरे सब पीरा जपत निरंतर हनुमत बीरा संकट ते हनुमान छुडावे मन क्रम वचन ध्यान जो सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोय अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को पावे जनम जनम के दुख बिसरावे अंत काल रघु पुर जाई जहाँ जन्म भक्त कहाई और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल जय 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 हनुमान गुसाई कृपा कर देव की नाई जो सतवार पाठ कर कोई झूठ ही बंदी महासुख हो ो यः पढे हनुमान चलीसा होय सिद्धि साखी गौरीसा तुलसीदास सदा जय नाथ हृदय हृदयमहडे मङ्गलमूरतिरूप राम लखन सीता सहित हृदय वसंसुर भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय